श्रीगुरुभ्यो नमः। पञ्चमः पाठः आसीत् कारणभेदः इति। तत्र आदितः अयुतसिद्धिः नाम का इति दृष्टमासीत्। तत्र केचन अंशाः त्यक्ताः आसन्, तत् किञ्चित् तत्र पश्यामः। आदितः किञ्चित् पुनः पूर्वतनपाठस्य पुनरावर्तनं कृत्वा अग्रे गच्छामः। तर्हि प्रमाकरणं प्रमाणं, तत्र करणं नाम व्यापार प्रकृष्टकारणम् इत्यर्थः। अतिशयित साधकतमं करणं, साधकतमं नाम अतिशयितं साधकं, साधकतमं प्रकृष्टकारणम् इत्यर्थः। कारणं नाम यस्य कार्यात् पूर्वभावो नियतः अनन्यतासिद्धश्च तत् कारणमिति। तत्र अनन्यतासिद्धः नाम अन्यतासिद्धिशून्यः इत्यर्थः। अन्यतासिद्धिः नाम क्लुप्तनियतपूर्ववर्तिना एव कार्यसम्भवे तत्सहभूतम् अन्यतासिद्धम् इति दृष्ट्वा पुनः कारणं त्रिविधं, समवायिकारणम्, असमवायिकारणं, निमित्तकारणमिति। तत्र प्रथमं समवायिकारणं, यत् समवेतं कार्यमुत्पद्यते तत् समवायिकारणम् इत्यपि दृष्टम्। अत्र समवायः कयोः भवति इत्युक्ते अयुतसिद्धयोः भवति इत्युक्तमासीत्। तत्र पङ्क्तिं किञ्चित् पश्यामः। तर्हि कौ अयुतसिद्धौ इत्युक्ते यथा अवयवावयविनौ, गुणगुणिनौ, क्रियाक्रियावन्तौ, जातिव्यक्तिविशेषनित्यद्रव्ये चेति इत्यस्ति। तत्र इदानीं किञ्चित् निरूपितमस्ति पुस्तके। पङ्क्तिं पश्यामः। अवयव्यादयो हि यथाक्रमम् अवयवाद्याश्रिताः एव अवतिष्ठन्ते अविनश्यन्तः इति। अवयव्यादयः, अवयव्यादयो हि यथाक्रमम् अवयवाद्याश्रिताः भवन्ति। अवयवी अवयवम् आश्रित्य तिष्ठति। यथा अत्र अवयवी अस्ति पटः, अवयवम् आश्रित्य तन्तुम् आश्रित्य तिष्ठति। तदेव अत्र उक्तम्। अवयवादयो हि, अवयवः पटः, तद् अवयवी पटः अवयवम् आश्रित्य नाम तन्तुम् आश्रित्य तिष्ठति। अवयव्यादयो हि यथाक्रमम् अवयवाद्याश्रिताः एव अवतिष्ठन्ते। कदा यावत् अविनश्यन्तः नाम अविनश्यदवस्थायां। यथा तन्तुषु पटस्य उत्पादः, तन्तुषु पटस्य स्थितिः, पटस्य स्थितिः, तन्तुषु पटस्य स्थितिः, तन्तुषु पटस्य स्थितिः, एतावत्पर्यन्तं। नाम तन्तुनाशपूर्वक्षणं यावत् अविनश्यदवस्थायां किमस्ति, अवयवी नाम पटः तन्तुमाश्रित्यैव तिष्ठति अत्र अविनश्यदवस्थायां। तदेव अत्र उक्तम्। अवयवादयो हि यथाक्रमम् अवयवाद्याश्रिताः एव अवतिष्ठन्ते। कदा यावत् अविनश्यन्तः, अविनश्यत् अवस्थापर्यन्तम् इत्यर्थः। अवस्थाः तु अनाश्रिता एव अवतिष्ठन्ते। विनश्यदवस्थाः तु अनाश्रिताः एव अवतिष्ठन्ते इत्यस्ति। विनश्यदवस्थायां नाम अत्र शततमक्षणः यदस्ति, विनश्यदवस्थायां तु किं भवति, अनाश्रिताः एव अवतिष्ठन्ते। अनाश्रितः भवति नाम अवयवे न तिष्ठति। अवयवः वर्तते परन्तु तन्तुः पटः नास्ति। तर्हि अवयवः अस्ति, तन्तुः, अवयवी नास्ति। तर्हि अवयविनः आश्रयः न अस्ति, परन्तु एतत् अनाश्रितमेव तिष्ठति। आश्रयस्य अपेक्षा नास्ति इदानीं पटस्य। कदा, विनश्य अवस्थायाम्। अतः एव उक्तं विनश्यदवस्थाः तु अनाश्रिताः एव तिष्ठन्ति। विनश्य अवस्थायां तु पटः अनाश्रित्यैव तिष्ठति नाम तस्य आश्रयः नापेक्षते एव अवतिष्ठन्ते। अवयव्यादयः नाम अवयवी पटः तन्तुम् अनाश्रित्य तन्तोः आश्रयं विना इव तिष्ठति। कदा, विनश्यदवस्थायां। तदेव उदाहरणं दत्तं। यथा तन्तुनाशे सति पटः, यथा तन्तुः नष्टः तथापि पटः तिष्ठति। कुत्र, विनश्यदवस्थायां। यथा वा आश्रये नाशे सति गुणः, तदत्र दत्तम्। आश्रयनाशे नाम पटः एव नष्टश्चेत् रूपस्तु तिष्ठति। तर्हि रूपं किं भवति, अनाश्रित्य तिष्ठति। पटम् आश्रित्य न तिष्ठति। इदानीं पटस्य आश्रयं विनापि तिष्ठति रूपम्। यथा वा आश्रयनाशे सति गुणः। तर्हि का नाम विनश्यता इत्युक्ते, विनश्यता तु विनाशकारणसामग्री सान्निध्यम्। अत्र विनश्यदवस्था इत्युक्ते एषः क्षणः खलु, अत्रापि एषः क्षणः विनश्यदवस्था इत्युच्यते।
तत्र इदानीं विनश्यता नाम किं? विनाशकारणसामग्री सान्निध्यं, विनाशस्य कारणीभूतसामग्री अस्ति, सामग्र्याः सान्निध्यम् अस्ति इत्यर्थः। तर्हि विनाशः, कस्य विनाशः अग्रे उच्यते? पटविनाशः। तर्हि पटविनाशस्य सामग्री कः? तन्तुनाशः। तन्तुनाशे पटनाशः, समवायिकारणनाशे कार्यनाशः इति नियमः। इदानीं पटः नश्यति चेत् तत् पूर्वं किं कारणम् अपेक्षते? किञ्चित् कारणम् अपेक्षते। पटनाशस्य कारणं किम् इत्युक्ते तन्तुनाशः एव, तन्तुनाशः एव। अत एव अत्रापि रूपस्य नाशस्य कारणं किं? पटनाशः एव। अत एव उक्तं विनश्यता तु विनाशकारणसामग्री सान्निध्यं। विनश्यता नाम का? तर्हि अत्र विनश्यता इत्यस्य कः अर्थः इत्युक्ते विनाशकारणसामग्री सान्निध्यं। कस्मिन् क्षणे अस्ति? अत्र शतमक्षणे अस्ति। शततमक्षणे अस्ति किम्? तन्तुनाशरूप विनाशकारणस्य, कस्य विनाशकारणस्य कारणं? पटनाशस्य कारणं तन्तुनाशस्य सान्निध्यं, सामीप्यम् अस्ति। कुत्र? अस्मिन् क्षणे इत्यतः एषः भवति विनश्यदवस्था। अत्रापि रूपनाशस्य कारणीभूतस्य कारणं किं? रूपनाशं प्रति कारणं किं? पटनाशः। पटनाशः अत्र अस्ति इत्यतः कारणसामग्री सान्निध्यम् अस्ति। किं कारणसामग्री? रूपस्य नाश सामग्री, रूपनाशकारणसामग्री। रूपनाशस्य कारणं पटनाशः, तादृशसामग्री सान्निध्यम् अस्ति अस्मिन् क्षणे इत्यतः विनश्य अवस्था इत्युच्यते, विनश्यता इत्युच्यते। अग्रे विनश्यति इत्यर्थः, विनश्यदवस्था अस्ति इति। तन्तुपटौ अवयविनौ तेन तयोः सम्बन्धः किं भवति? तन्तु अनन्तरं पटः, अवयव अवयवी, अतः तयोः सम्बन्धः समवायः अयुतसिद्धत्वात्। अग्रे सर्वम् अस्माभिः दृष्टमासीत्। कदा यावत् दृष्टमासीत् इत्युक्ते गुणानां समवायिकारणम्। अधुना अग्रे किं किं दृष्टमासीत्? आदौ एकवारं द्रष्टव्यं। किमासीत्? समानकाले इदानीं पटस्य कारणं भवति तन्तुः इत्युक्तं, तर्हि समवायिकारणं तन्तुः भवति इत्युक्तं। तदा प्रश्नः आगतः, समानकालीनत्वम् अस्ति कयोः? पूर्वपक्षः रूपानन्तरं द्रव्यस्य समानकालीनत्वात्, गुणगुणिनोः समानकालीनत्वात् पौर्वापर्यं नास्ति। एतत् पूर्वं रूपं पूर्वम् अथवा घटः पूर्वं रूपम् अनन्तरम् इति पौर्वापर्यभावः नास्ति। अतः कार्यकारणभावः कथम् उच्यते? घटरूपं प्रति घटः कारणमिति, समवायिकारणमिति कथम् उच्यते इति प्रश्नः आसीत्। यथा विषाणः गोः भवति, युगपत् उत्पद्यते, ततः समानकालीनत्वमेव तयोः, पौर्वापर्यभावः नास्ति, कार्यकारणभावः अनयोः नास्ति। यथा तद्वत् अत्रापि कार्यकारणभावः न स्यात् खलु घटरूपस्य घटस्य च इति प्रश्नः आसीत्। अग्रे समाधानं किम् उक्तं? प्रथमक्षणे निर्गुणः एव घटः उत्पद्यते, द्वितीयक्षणे घटे रूपमायाति, अतः कारणं पूर्वमस्ति नाम घटः, पश्चात् कार्यं जायते घटगतरूपम् इत्यतः। कारणं पूर्वं, कार्यं पश्चात् इत्यतः पौर्वापर्यभावः अस्ति, एतत् पूर्वम् एतत् पश्चात् इति। समानकालीनत्वमपि अधुना नास्ति, एतत् प्रथमक्षणे एतत् द्वितीयक्षणे जायते इत्यतः दोषः नास्ति। नाम अनयोः कार्यकारणभावः भवितुम् अर्हति, नाम घटरूपं प्रति घटः समवायिकारणं भवितुम् अर्हति इति समाधानं दत्तम्। एतत् सर्वं दृष्टमासीत्। इदानीम् अग्रे प्रश्नः कः इत्युक्ते, पङ्क्तिमादौ पश्यामः। पश्यन्तु, नन्वेवं सति प्रथमक्षणे घटो अचाक्षुषः स्यात् अरूपि द्रव्यत्वात् वायुवत्, तदेव हि द्रव्यं चाक्षुषं यत् महत्त्वे सत्युद्भूतरूपवत्। अधुना आशङ्का अस्ति, पूर्वं किम् उक्तं सिद्धान्तिना? तदादौ द्रष्टव्यं। प्रथमक्षणे निर्गुणः घटः, द्वितीयक्षणे तत्र रूपादिकम् उत्पद्यते इत्युक्तं। तर्हि इदानीं प्रश्नः, आदौ एतत् ज्ञातव्यं, कार्यकारणभावः अस्ति कश्चन, प्रत्यक्षं प्रति उद्भूतरूपं महत्त्वञ्च कारणमिति कार्यकारणभावः। प्रत्यक्षं प्रति, यथा इदानीं पुष्पम् अस्माभिः द्रष्टव्यमस्ति चेत् कारणद्वयम् अपेक्षते, तद्विना प्रत्यक्षं भवितुं नार्हति। प्रत्यक्षं नाम चाक्षुषप्रत्यक्षं प्रति इत्यर्थः।
चक्षुषा यदि द्रष्टव्यं नयने चक्षुरेन्द्रियेण यदि द्रष्टव्यं तर्हि कारणद्वयम् अपेक्षते। एकं तु महत्त्वं, महत्त्वं नाम बृहत् भवेत्, महत् परिमाणविशेषः, महत्त्वम् इति परिमाणविशेषः। परिमाणं चतुर्विधम्, अणु महत् ह्रस्वं दीर्घं चेति। अणुः नाम बहु सूक्ष्मः भवति, अणुः महत् नाम द्रष्टुं योग्यं यत् सर्वम् अस्ति तत्सर्वं महत् परिमाणं। दीर्घं नाम दीर्घम् अणु महत्, दीर्घं ह्रस्वं नाम शार्ट्, लघु इति। परन्तु महत्त्वम् अस्ति चेदेव प्रत्यक्षं भवितुम् अर्हति। अत्र महत्त्वं यथा अत्र गोलके अथवा कन्दुके महत्त्वम् अस्ति, अतः दृश्यते। तद्वदेव पाटलपुष्पे महत्त्वम् अस्ति, अतः पाटलपुष्पं दृश्यते। केवलं महत्त्वम् अस्ति चेदपि पर्याप्तं नास्ति। किम् अपेक्षते? उद्भूतरूपमपि अपेक्षते। उद्भूतरूपं नाम प्रत्यक्षयोग्यं रूपम्, उद्भूतत्वं नाम प्रत्यक्षयोग्यत्वम् इत्यर्थः। तर्हि प्रत्यक्षयोग्यं रूपं भवेत्, प्रत्यक्षयोग्यं रूपं भवेत्, तर्हि एव तद् द्रष्टुं शक्यते। यथा वायौ रूपं नास्ति, उद्भूतरूपं नास्ति, वायौ रूपमस्ति वा? नास्ति खलु, अतः तद् द्रष्टुं न शक्यते। अतः उद्भूतरूपम्, अत्र पश्यतु, अत्र पाटलपुष्पे रक्तवर्णः अस्ति, उद्भूतः, प्रत्यक्षयोग्यः, द्रष्टुं शक्यते, प्रत्यक्षं भवति। अतः उद्भूतरूपं महत्त्वञ्च यस्मिन् भवति, यस्मिन् द्रव्ये भवति, तमेव द्रव्यं द्रष्टुं शक्नुमः चक्षुरेन्द्रियेण। अतः प्रत्यक्षं प्रति नाम विशिष्य चाक्षुषप्रत्यक्षं प्रति किम् अपेक्षते? उद्भूतरूपं महत्त्वञ्च कारणम् इति कार्यकारणभावः। अधुना आशङ्का, अत्र प्रथमक्षणे किमुक्तं? घटः निर्गुणः, द्वितीयक्षणे घटगतरूपादिकम् उत्पद्यते। अत्र प्रथमक्षणः निर्गुणः, अत्र दर्शयितुं न शक्यते, सामान्यतया चिन्तयन्तु। तर्हि प्रथमक्षणे निर्गुणः, द्वितीयक्षणे तु घटगतरूपादिकम् उत्पद्यते इत्युक्तं। तर्हि अधुना प्रश्नः, प्रथमक्षणे निर्गुणः नाम तत्र रूपं नास्ति, रसः नास्ति, किमपि नास्ति, परन्तु रूपं तु नास्त्येव। तर्हि पूर्वं किम् उक्तं? प्रत्यक्षं प्रति उद्भूतरूपं महत्त्वञ्च कारणम् इत्युक्तं। तदधुना नास्ति, उद्भूतरूपम् अत्र प्रथमक्षणे घटे नास्त्येव। तर्हि घटः अचाक्षुषः स्यात्, घटस्य प्रत्यक्षं न स्यात् कदा? प्रथमक्षणे इत्यापत्तिः। तदेव पङ्क्तिं पश्यतु, नन्वेवं सति। एवं सति नाम प्रथमक्षणे निर्गुणः घटः उत्पद्यते, द्वितीयक्षणे घटगतरूपादिकम् उत्पद्यते इति स्वीकारे किं भवति? प्रथमक्षणे घटो अचाक्षुषः स्यात्, प्रथमक्षणे घटस्य प्रत्यक्षमेव न स्यात्। अत्र मया दर्शितं, परन्तु प्रत्यक्षं भवितुमेव न अर्हति, यथा रूपादिकं नास्ति खलु। अत्र तु इदानीं रूपमेव अस्ति, श्वेतवर्णः अथवा, अतः एतत् न स्वीकर्तुं शक्यते, सामान्यतया दर्शितं। प्रथमक्षणे घटो अचाक्षुषः स्यात् नाम घटे रूपादिकं न स्यात्। यदि रूपं नाङ्गीक्रियते तर्हि किं स्यात्? अचाक्षुषः, चक्षुरिन्द्रियेण प्रत्यक्षविषयः न स्यात्, चक्षुरिन्द्रियेण द्रष्टुं न शक्येत। कुतः? अरूपी द्रव्यत्वात्। रूपी द्रव्यं न, इदानीं घटः, अत्र घटे रूपं नास्ति, प्रथमक्षणे निर्गुणः खलु, अतः निर्गुणघटश्चेत् तत्र रूपं नास्त्येव, अतः अरूपी द्रव्यत्वात्, रूपं नास्ति इत्यतः घटस्य चाक्षुषप्रत्यक्षत्वं न स्यात् इत्याक्षेपः। कुतः? उदाहरणं दृष्टान्तमपि दर्शयति, वायुवत्। वायुः यथा वायुः वाति खलु, तदा तु तस्य रूपं नास्ति, वायोः उद्भूतरूपं नास्ति। प्रत्यक्षं प्रति, चाक्षुषप्रत्यक्षं प्रति तु उद्भूतरूपं महत्त्वञ्च कारणं, परन्तु अत्र रूपं नास्ति इत्यतः तस्य प्रत्यक्षं न स्यात् इत्यापत्तिः। तदेव नन्वेवं सति नाम प्रथमक्षणे निर्गुणः घटः उत्पद्यते, द्वितीयक्षणे घटादिकरूपादिकम् उत्पद्यते इति स्वीकारे प्रथमक्षणे घटो अचाक्षुषः स्यात्। इदानीं प्रथमक्षणे निर्गुणः एव घटः अस्ति, तत्र किमपि गुणः नास्ति, रूपादिकं नास्ति इत्यतः तस्य प्रत्यक्षत्वम् अचाक्षुषत्वं स्यात्, नाम चक्षुरिन्द्रियजन्यप्रत्यक्षविषयो न स्यात् सः घटः। अरूपी द्रव्यत्वात्, रूपं नास्ति इत्यतः। वायुवत्, यथा वायुः तथा। तदेव हि द्रव्यं चाक्षुषं यत् महत्त्वे सत् युद्भूतरूपवत्। तदेव द्रव्यं चाक्षुषं भवति। किं द्रव्यं? यथा अत्र दर्शितं, तदेव द्रव्यं चाक्षुषं भवति यस्मिन् महत्त्वमस्ति, उद्भूतरूपं च अस्ति।
तदेव वदति तदेव हि द्रव्यं चाक्षुषं तदेव द्रव्यं चाक्षुषं भवति चक्षुरिन्द्रियजन्यप्रत्यक्षविषयः भवति किमर्थं यन्महत्त्वे सति उद्भूतरूपवत् यत्र महत्त्वं वर्तते उद्भूतरूपं प्रत्यक्षयोग्यरूपमपि वर्तते महत्त्वपरिमाणं वर्तते प्रत्यक्षयोग्यरूपमपि वर्तते तर्हि एव तत् प्रत्यक्षं चाक्षुषं भवितुम् अर्हति इति अद्रव्यञ्च स्यात् गुणाश्रयत्वाभावात् गुणाश्रयो द्रव्यमिति हि द्रव्यलक्षणम् इदानीम् अपरा काचित् आशङ्का किमुक्तं प्रथमक्षणे निर्गुणः घटः उत्पद्यते इत्युक्तं द्रव्यस्य लक्षणमस्ति गुणाश्रयत्वं द्रव्यस्य लक्षणम् इति किं गुणाश्रयत्वं द्रव्यस्य लक्षणम् इत्यस्ति तर्हि गुणस्य आश्रयीभूतं यद्भवति तदेव किं भवति द्रव्यं भवति यथा इदानीं पुस्तके हरितवर्णः अस्ति तर्हि हरितवर्णस्य आश्रयः कः पुस्तकं तर्हि गुणः कः रूपं तस्य आश्रयः पुस्तकं तर्हि गुणाश्रयत्वं द्रव्यस्य लक्षणं द्रव्यं किं पुस्तकम् अतः द्रव्यस्य लक्षणं किं गुणाश्रयत्वम् अथवा अन्यत्र स्वीक्रियतां वस्त्रे इदानीं रक्तवर्णः अस्ति रक्तवर्णस्य आश्रयः कः वस्त्रम् अतः गुणः कः रूपं रूपस्य आश्रयः भवति वस्त्रं गुणाश्रयत्वं द्रव्यस्य लक्षणम् अथवा जामुन् स्वीक्रियतां जामुन् मध्ये मधुररसः अस्ति रसोऽपि गुणः रसः इति गुणः तस्य आश्रयः कः जामुन् नाम जामुन् मधुरं तस्य आश्रयः भवति जामुन् इत्यतः जामुनपि द्रव्यमेव तर्हि गुणाश्रयत्वं द्रव्यस्य लक्षणम् इत्यस्ति तथा च अत्र किं जातं गुणः नाम रूपं तस्य आश्रयः कः प्रथमक्षणे विद्यमानः घटः इति वक्तव्यं परन्तु अत्र रूपमधिकं नास्त्येव किमपि गुणः नास्ति न रूपं न रसः न स्पर्शः किमपि नास्ति प्रथमक्षणे तर्हि गुणाश्रयत्वं द्रव्यस्य लक्षणम् इत्युक्तम् इदानीं गुणः एव नास्ति खलु प्रथमक्षणे तर्हि तस्य आश्रयः द्रव्यम् इति कथम् उच्यते तर्हि प्रथमक्षणे घटः द्रव्यमपि न स्यात् घटः द्रव्यं भवितुं नार्हति कदा प्रथमक्षणे किमर्थं तत्र रूप रस गन्ध स्पर्श संख्या किमपि नास्ति अधुना गुणादीनाम् अभावात् तदेव उक्तम् अद्रव्यं च स्यात् द्रव्यमेव न भवति इदानीं घटः द्रव्यमिति कदा उच्यते यदा तत्र गुणादिकं भवति इदानीं प्रथमक्षणे घटे गुणादिकं नास्ति खलु तर्हि तद् द्रव्यमिति कथम् उच्यते इति प्रश्नः अद्रव्यं च स्यात् द्रव्यं न स्यात् कुतः गुणाश्रयत्वाभावात् तत्र किमपि गुणः नास्ति खलु निर्गुणः इति कथयति तर्हि गुणाश्रयत्वाभावात् किं स्यात् अद्रव्यं स्यात् इत्यापत्तिः कुतः एवम् उच्यते अग्रे कथयति गुणाश्रयो द्रव्यमिति हि द्रव्यलक्षणं यतः द्रव्यलक्षणं सिद्धमेव अस्ति गुणाश्रयत्वं द्रव्यस्य लक्षणम् इति अतः किं भवति गुणाश्रयत्वं द्रव्यस्य लक्षणमिति यदि स्वीक्रियते तर्हि किं स्यात् प्रथमक्षणे घटे किमपि गुणः नास्ति तर्हि घटः द्रव्यं न स्यात् कदा प्रथमक्षणे इत्याक्षेपः कस्य पूर्वपक्षः एवम् अग्रे सिद्धान्तः किम् उच्यते सिद्धान्ते सत्यं प्रथमक्षणे घटो यदि चक्षुषा न गृह्यते का नो हानिः अस्तु प्रथमक्षणे घटः न गृह्यते चक्षुषा तर्हि हानिः किमपि अस्ति वा नष्टं किमपि अस्ति वा नास्त्येव किमपि क्लेशः तु नास्ति अतः अस्तु चक्षुषा न गृह्यते प्रथमक्षणे तथैव स्वीकुर्मः न हि सगुणोत्पत्तिपक्षेऽपि निमिषावसरे घटो गृह्यते यतः पूर्वपक्षी यः कथयन्नस्ति तस्य पक्षेऽपि किम् अस्ति सगुणोत्पत्तिपक्षे नाम गुणः उत्पद्यते इति ये कथयन्ति तेषां पक्षेऽपि किम् अस्ति प्रथमनिमिषावसरे नाम प्रथमक्षणे घटो न गृह्यते नाम तेषां पक्षेऽपि तथैव अस्ति गुणः न गृह्यते प्रथमक्षणे नाम घटः न गृह्यते गुणः न घटस्य प्रत्यक्षं नाङ्गीक्रियते तैः अपि प्रथमक्षणे तद्वत् ममापि अत्र प्रथमक्षणे प्रत्यक्षं न भवति अस्तु तर्हि का हानिः स्वीकुर्मः इत्येव सिद्धान्ते समाधानं तर्हि प्रथमः दोषः वारितः इति न हानिः नास्ति इत्युक्तं प्रथमदोषः कः आसीत् रूपाभावात् प्रत्यक्षं न स्यात् इति दोषः आसीत् तथा दोषः आशङ्कयितुं न शक्यते
यथा किमपि क्लेशः नास्ति, दोषः इति न भवति इति समाधानं। द्वितीयं किं पश्यतु, न हि सगुण एतत् जातं खलु, तेन व्यवस्थितमेतत् निर्गुण एव प्रथमं घटः उत्पद्यते, द्वितीयादिक्षणेषु चक्षुषा गृह्यते। अस्तु, प्रथमक्षणे घटः न गृह्यते, अस्माभिः तथैव स्वीक्रियते। द्वितीयक्षणे तु घटः गृह्यते। किमर्थं? द्वितीयक्षणे रूपम् उत्पद्यते। प्रथमक्षणे निर्गुणश्चेदपि द्वितीयक्षणे घटादिरूपम् उत्पद्यते इत्यतः द्वितीयक्षणे तु तस्य प्रत्यक्षं, घटस्य प्रत्यक्षं भवितुम् अर्हति इत्येव समाधानम्। तदेव उक्तं, तेन व्यवस्थितम् एतत्, एतेन किं व्यवस्थापनं जातं? यथा पूर्वपक्षेपि तथैव अङ्गीकृतं, प्रथमक्षणे घटः न गृह्यते इति, तद्वदेव अस्माभिः अपि स्वीक्रियते, अतः हानिः किमपि नास्ति। इत्थञ्च प्रथमक्षणे निर्गुणः एव घटः उत्पद्यते इति सिद्धम्। तेन व्यवस्थितमेतत्, तेन नाम एवं कथनेन किं सिद्धं? व्यवस्थितमेतत् निर्गुणः एव प्रथमं घटः उत्पद्यते, तर्हि प्रथमक्षणे निर्गुणः एव घटः उत्पद्यते इति सिद्धम्। द्वितीयादिक्षणेषु चक्षुषा गृह्यते। द्वितीयादिक्षणे, द्वितीय तृतीय चतुर्थादिक्षणे किं भवति? घटः चक्षुषा गृह्यते, चक्षुरिन्द्रियेण द्रष्टुं शक्यते। कुतः? द्वितीयादिक्षणे रूपम् उत्पद्यते, द्वितीयादिक्षणेषु चक्षुषा गृह्यते अग्रे। न च प्रथमे क्षणे गुणाश्रयत्वाभावात् द्रव्यत्वापत्तिः, समवायिकारणं द्रव्यमिति द्रव्यलक्षणयोगात्। इदानीं किञ्चित् परिवर्तयति सिद्धान्ति। पूर्वपक्षिणा किम् उक्तं? प्रथमक्षणे निर्गुणः घटः इति यदि स्वीक्रियते तर्हि गुणाश्रयत्वं द्रव्यस्य लक्षणमित्यस्ति, अत्र तु गुणः नास्ति, तर्हि प्रथमक्षणे घटः द्रव्यं न स्यात् इत्यापत्तिः पूर्वपक्षेण दत्तमासीत्। अधुना नाम एषा आपत्तिः पूर्वपक्षेण दत्ता आसीत्। अधुना तस्य समाधानार्थं कथयति सिद्धान्ति, गुणाश्रयत्वं द्रव्यस्य लक्षणमिति अस्माभिः न स्वीक्रियते। अत्र मया स एव क्रमः दर्शितः। अस्तु, अग्रेपि अस्ति तदिति चिन्तयामि। अत्र अस्ति, पश्यतु। अत्र पुनः पूर्वपक्षसिद्धान्तादिकमस्ति, तत् स्वयं पठन्तु। आदितः अत्र इतः पश्यामः। प्रथमक्षणे घटस्य प्रत्यक्षाभावेपि हानिः नास्ति इति एकं समाधानं दत्तं खलु। द्वितीयक्षणे एव तस्य प्रत्यक्षं जातम्। इदानीं द्रव्यं किमुक्तं? गुणाश्रयत्वं द्रव्यस्य लक्षणम् इत्युक्तं। प्रथमक्षणे घटे गुणः नास्ति किमपि, तर्हि प्रथमक्षणे घटं द्रव्यं न स्यात् इति आक्षेपः आसीत्। तत्र समाधानं कथयति, द्रव्यस्य लक्षणं किञ्चित् भिन्नरीत्या उच्यते। गुणाश्रयत्वं द्रव्यस्य लक्षणमिति नोच्यते, अपि तु किं? समवायिकारणाश्रयत्वम् अथवा समवायिकारणं कारणाश्रयत्वम् इति न, समवायिकारणं द्रव्यं। किं? समवायिकारणत्वं द्रव्यस्य लक्षणं। समवायिकारणं यद्भवति तद् द्रव्यं भवति। उदाहरणार्थं तदा पुस्तकं स्वीकृतं खलु। हरितवर्णः अस्ति, तस्य आश्रयः कः? पुस्तकं। हरितवर्णः इत्युक्ते रूपं। रूपं केन सम्बन्धेन पुस्तके भवति? समवायसम्बन्धेन, नित्यसम्बन्धेन। अतः समवायिकारणं रूपस्य, हरितवर्णस्य समवायिकारणं किं? पुस्तकम्। अतः समवायिकारणं सर्वदा द्रव्यं भवति। तद्वदेव अत्र रक्तवर्णः वस्त्रे, तस्य आश्रयः कः? पटः नाम वस्त्रं। केन सम्बन्धेन तत्र रक्तवर्णः अस्ति? समवायसम्बन्धेन अस्ति। तर्हि समवायिकारणं कस्य? रूपस्य समवायिकारणं भवति वस्त्रं, रक्तरूपस्य समवायिकारणं भवति वस्त्रम्। अतः समवायिकारणत्वमेव द्रव्यस्य लक्षणमिति स्वीकुर्मः। अधुना तु आपत्तिः नास्ति। पश्यतु, अत्र निर्गुणः स्यात् घटः, प्रथमक्षणे गुणः न स्यात्, परन्तु समवायिकारणं तु भवति एषः घटः। कस्य समवायिकारणं भवति एषः घटः? द्वितीयक्षणे उत्पद्यमान घटगतरूपस्य समवायिकारणं भवति घटः। अतः समवायिकारणं तु भवति घटः इत्यतः घटः द्रव्यं भवितुम् अर्हति, दोषः नास्ति इति समाधानम्। अतः गुणाश्रयत्वं द्रव्यस्य लक्षणमिति नोच्यते, अपि तु समवायिकारणत्वम् अथवा समवायिकारणताश्रयत्वं
द्रव्यस्य लक्षणमिति उच्यते। एवं सति प्रथमक्षणे निर्गुणश्चेदपि घटः समवायिकारणं तु भवति घटगतरूपस्य इत्यतः तस्य नाम घटः द्रव्यं भवितुम् अर्हति प्रथमक्षणेऽपि इति सिद्धं भवति। तदेव अत्र उक्तं, पश्यतु। समवायिकारणं द्रव्यम्, अतः प्रथमक्षणे विद्यमानः निर्गुणः घटः समवायिकारणं भवति, कस्य? घटगतरूपस्य भवति इत्यतः घटः द्रव्यं भवितुम् अर्हति। अथवा इतोपि एकं समाधानं कथयति, यदि समवायिकारणं द्रव्यस्य लक्षणमिति मास्तु इति आशङ्का यस्य अस्ति तस्य कृते। अथवा गुणाश्रययोग्यत्वं द्रव्यस्य लक्षणं, तर्हि इदानीं द्रव्यस्य लक्षणं यदि तेन किम् उक्तं? गुणाश्रयत्वं द्रव्यस्य लक्षणमिति स्वीकृत्य उक्तं खलु पूर्वपक्षिणा पृष्टं। गुणाश्रयत्वं द्रव्यस्य लक्षणमिति स्वीकृत्य उक्तं केन? पूर्वपक्षिणा। द्रव्यं न स्यात् खलु, प्रथमक्षणे निर्गुणः अस्ति खलु इति। तत्र समाधानं सिद्धान्तिना एकं समाधानं तु दत्तं, किं? लक्षणमेव परिवर्तनीयं। किमिति? समवायिकारणं द्रव्यम् इति वक्तव्यम्, अथवा समवायिकारणत्वं द्रव्यस्य लक्षणमिति वक्तव्यम् इति समाधानं दत्वा कृतवान्। अन्यदपि समाधानं वदति, किं? यदि गुणाश्रयत्वम् इत्येव भवता अङ्गीक्रियते तर्हि तत्रैव किञ्चित् योजयामः। पूर्वं तु पूर्वपक्षिणा गुणाश्रयत्वं द्रव्यस्य लक्षणमिति स्वीकृत्य उक्तं खलु, तत्रैव किञ्चित् योज्यते, किं? गुणाश्रययोग्यत्वम् इति। अस्तु, इदानीं पश्यतु, अत्र गुणः न स्यात् प्रथमक्षणे, गुणाश्रयत्वं न स्यात्, परन्तु गुणाश्रययोग्यत्वं तु अस्ति खलु अस्य। किमर्थम्? एषः एव घटः द्वितीयक्षणे रूपयुक्तः भवति, यथा पूर्वमासीत्। इदानीं घटः यदा सम्पूर्णम् उत्पद्यते द्वितीयक्षणे, तदा रूपस्य आश्रय तु भवति एषः घटः। कदा? द्वितीयक्षणे। प्रथमक्षणे न स्यात्, प्रथमक्षणे निर्गुणः स्यात्, परन्तु द्वितीयक्षणे तु तत्र गुणादिकम् उत्पत्तुम् अर्हति खलु। तर्हि अधुना योग्यता न स्यात्, परन्तु अग्रे योग्यता भवितुम् अर्हति खलु। अतः गुणाश्रययोग्यत्वं तु अस्ति। यथा दण्डेन घटः निर्मीयते। दण्डः किमर्थम् अपेक्षते? चक्रभ्रमणार्थं दण्डः अपेक्षते। तदा कुलालगृहे एकः दण्डः अस्ति, तेन दण्डेन सह चक्रं चालयति, घटं निर्माति। तर्हि तत्र कुलालगृहे विद्यमानस्य दण्डस्य तु घटं जनयति इति तु अस्ति। परन्तु अरण्ये कश्चन दण्डः अस्ति, तस्यापि दण्डस्य घटजननयोग्यत्वं तु अस्ति। घटजनने सामर्थ्यं तु अस्ति खलु तस्य। अरण्ये अस्ति, तत् न उपयुज्यते, परन्तु कदाचिद्वा सः तद् आनयेत्, अत्र उपयोगं कुर्यात्। नाम तेन तस्य दण्डस्य, कस्य दण्डस्य? अरण्यस्थदण्डस्य घटजननयोग्यत्वं तु अस्ति, स्वरूपयोग्यत्वम् इत्युच्यते तत्। फलोपदायकत्वं, स्वरूपयोग्यत्वम् इति द्विविधम्। फलोपदायकत्वं नाम फलं प्रति सहकारी भवति। अत्रैव कुत्र? कुलालगृहे एव यः दण्डः अस्ति तत् फलम् उत्पादयति, परन्तु अरण्ये विद्यमानः दण्डः फलं नोत्पादयति अधुना, परन्तु कालान्तरे उत्पादयितुं शक्नोति, योग्यत्वं तु अस्ति तस्मिन् दण्डे। तद्वदेव अत्र इदानीं गुणाश्रयः न स्यात् एषः घटः, परन्तु द्वितीयक्षणे तु भवितुमर्हति। गुणाश्रययोग्यत्वं तु अस्ति, अस्य स्वरूपयोग्यत्वं तु अस्ति, यथा अरण्यस्थदण्डस्य अस्ति। तदेव अत्र उक्तम्। गुणाश्रयत्वम् अग्रे, अथवा गुणाश्रययोग्यत्वं किमस्ति? द्रव्यस्य लक्षणम् इति वक्तव्यम्। गुणाश्रययोग्यत्वम् इति। तर्हि का नाम योग्यता? योग्यता नाम योग्यता च गुणाभावाभावः। गुणाभावाभावः नाम गुणः इत्यर्थः। गुणाभावाभावः इत्युक्ते किं? गुणः इति। तर्हि योग्यता नाम गुणाभावाभावः। अत्र पश्यामः पङ्क्तवादौ। न च प्रथमक्षणे गुणाश्रयत्वाभावात् द्रव्यत्वापत्तिः। गुणाश्रयत्वं नास्ति इत्यतः द्रव्यत्वं न स्यात् इति नाशङ्कनीयं। कुतः? समवायिकारणं द्रव्यमिति द्रव्यलक्षणयोगात्। तर्हि समवायिकारणं द्रव्यमिति
द्रव्यस्य लक्षणं वक्तव्यम् इत्थञ्च अत्र प्रथमक्षणे निर्गुणे घटेपि निर्गुणः घटः अपि समवायिकारणं तु भवति कस्य द्वितीयक्षणे उत्पद्यमानघटगतरूपस्य इत्यतः द्रव्यं भवितुम् अर्हति इति जातम् योग्यतया गुणाश्रयत्वाच्च इत्युक्तम् अथवा गुणाश्रयत्वम् इत्येव यदि स्वीकृत्य वक्तव्यं तर्हि किञ्चित् परिवर्तनीयं किं गुणाश्रययोग्यत्वं द्रव्यस्य लक्षणम् इति वक्तव्यम् योग्यतया गुणाश्रयत्वाच्च योग्यता नाम का इत्युक्ते गुणानाम् अत्यन्ताभावः गुणानाम् अत्यन्ताभावः एव किमुच्यते योग्यता इत्युच्यते अत्र गुणाश्रयत्व योग्यता इत्यस्ति तर्हि गुणाश्रय गुणाभावः अभावद्वयं द्वितीयाभावः प्रथमाभावः प्रतियोगिस्वरूपः इति नियमः द्वितीयाभावः प्रथमाभावः प्रतियोगिस्वरूपः इति तर्हि अत्र अभावद्वयमस्ति गुणाभावः प्लस् अभावः गुणाभावः इति अभावद्वयमस्ति अभावद्वयं यदा भवति तदा द्वितीयाभावः नाम कः गुणाभावः द्वितीयाभावः प्रथमा अभावः कः गुणाभावः तस्य प्रतियोगी भवति गुणः प्रतियोगी नाम किं यस्य अभावः उच्यते स प्रतियोगी इदानीं घटाभावः उच्यते तस्य प्रतियोगी घटः पटाभावस्य प्रतियोगी घटाभावस्य प्रतियोगी घटः पटाभावस्य प्रतियोगी पटः दण्डाभावस्य प्रतियोगी पुस्तकाभावस्य प्रतियोगी पुस्तकं तत्र उक्त प्रतियोगी अनुयोगी अन्यत् कुत्र सम्बन्धस्य प्रतियोगी अनुयोगी इति द्विविधा भवति अत्र अभावस्य प्रतियोगी कश्चन भवति सम्बन्धस्य प्रतियोगी इति अन्यत् भवति अस्माभिः पूर्वं दृष्टं खलु समवायस्य यथा भूतले घटः अस्ति तर्हि घटस्य प्रतियोगी घटः संयोगेन भूतले अस्ति तर्हि संयोगस्य अनुयोगी किं भवति स्म भूतलं प्रतियोगी भवति स्म घटः खलु सः अन्यः प्रकारः सम्बन्धस्य अनुयोगी प्रतियोगी इति अन्यत् अत्र इदानीम् अभावस्य प्रतियोगी भवति कस्य अभावः उच्यते घटाभावः उच्यते तस्य प्रतियोगी तर्हि किं भवति घटः एव प्रतियोगी लक्षणं किम् इत्युक्ते यस्य अभावः उच्यते स प्रतियोगी यस्य अभावः उच्यते कस्य अभावः उच्यते घटाभावः उच्यते तर्हि तस्य प्रतियोगी घटः एव इदानीम् अत्र पुस्तकमेव भवान् न जानाति तर्हि अत्र पुस्तकस्य अभावः अस्ति इति भवान् वक्तुं शक्नोति वा न अत्र इदानीं नारायणमेव अहं न जानामि कः सः न जानामि तर्हि नारायणस्य अभावः अस्ति इति वक्तुं शक्नोमि वा अथवा अत्र अस्ति कश्चन कः कोऽपि अस्ति रमेशः इति कश्चन अस्ति इति चिन्तयतु तस्य परिचयः एव मया सह नास्ति तर्हि अत्र रमेशस्य अभावः अस्ति इति अहं वक्तुं शक्नोमि वा न तर्हि अभावज्ञानं प्रति प्रतियोगिज्ञानं कारणं भवति प्रतियोगी नाम इदानीं रमेशः तस्य ज्ञानं विना रमेशस्य अभावः वक्तुं न शक्यते अभावं प्रति प्रतियोगी अपेक्षते प्रतियोगी अस्ति चेदेव अभावः वक्तुं शक्यते इदानीम् अत्र पुस्तकमस्ति तर्कभाषापुस्तकमस्ति अहं जानामि तर्कभाषापुस्तकम् इत्थमस्ति इति अत्र हिन्दीव्याख्यानमस्ति संस्कृतव्याख्यानमस्ति इत्यादिकं जानामि अथवा पुस्तकमस्ति इति जानामि तर्हि एव अद्य भवान् पुस्तकं नानीतवान् वा तर्कभाषापुस्तकं नास्ति इति वक्तुं शक्नोमि ह्यः दृष्टवती पुस्तकं जानामि पुस्तकं नाम एतादृशं तर्हि अद्य वक्तुं शक्नोमि पुस्तकं नास्ति खलु अत्र तर्कभाषापुस्तकम् इति अतः अभावबुद्धिं प्रति प्रतियोगिज्ञानं कारणं भवति अतः प्रतियोगी नाम यस्य अभावः उच्यते स प्रतियोगी घटाभावः उच्यते चेत् प्रतियोगी घटः पटाभावः उच्यते चेत् प्रतियोगी दण्डाभावः उच्यते चेत् प्रतियोगी पुस्तकाभावः उच्यते चेत् प्रतियोगी पुस्तकम् इति अस्ति तर्हि अत्र योग्यता नाम किमुक्तं गुणाभावः अधुना पश्यतु द्वितीया अभावः प्रथमाभावप्रतियोगिस्वरूपः भवति
द्वितीयः अभावः अत्र अभावद्वयमस्ति गुणाभावः तस्य अभावः तर्हि द्वितीयाभावः प्रथमा अभावस्य प्रतियोगी भवति प्रतियोगी कः इदानीं गुणाभावस्य प्रतियोगी गुणः अतः गुणस्वरूपः भवति अत्र समाधानान्तरमपि दत्तम् अत्र योग्यता इत्यस्य विषये इतोपि ज्ञातव्यं मयापि सामान्यतया योग्यत्वं नाम इदानीं चिन्तयन्तु स्वरूपयोग्यत्वम् इति नाम तस्य सामर्थ्यम् अस्ति गुणाश्रयः भवितुम् अर्हति द्वितीयक्षणे इति अत्र गुणाभावः इति किमर्थम् उक्तम् इत्युक्ते कथयति प्रतियोगिव्यधिकरणगुणाभावशून्यत्वं तदेव अत्र उक्तम् अस्य विवरणम् अत्र करोमि अहं प्रतियोगिव्यधिकरणगुणाभावशून्यत्वं द्रव्यस्य लक्षणम् इति सिद्धान्तः तदग्रे वक्ष्यते अत्र कथमित्युक्ते प्रतियोगी पश्यामः प्रतियोगी व्यधिकरण अन्तिमलक्षणं तु एतदेव द्रव्यस्य अथवा एतत् श्वः वदामि वा अथवा किञ्चित् वदामि यस्य अभावः उच्यते स प्रतियोगी इदानीम् उक्तं खलु प्रतियोगी समानाधिकरणं नाम किम् इति आदौ पश्यामः अनन्तरम् अस्य विवरणं श्वः करिष्यामि वृक्षः अस्ति वृक्षे अग्रदेशे कपिः वर्तते तर्हि अग्रदेशावच्छेदन अग्रदेशे किमस्ति कपिसंयोगः अस्ति कपिः संयुक्तः अस्ति तर्हि अग्रदेशे कपिसंयोगः अस्ति मूलदेशे तु कपिसंयोगः नास्ति तर्हि एकस्मिन्नेव अधिकरणे प्रतियोगी अभावश्च भवति चेत् प्रतियोगी समानाधिकरणः इत्युच्यते यथा एकस्मिन्नेव अधिकरणे कुत्र वृक्षे कपिसंयोगोऽपि अस्ति कुत्र अग्रदेशे तस्य अभावोऽपि अस्ति कपिसंयोगस्य अभावः अस्ति कुत्र मूलदेशे अस्ति अग्रदेशे कपिसंयोगः मूलदेशे कपिसंयोगस्य अभावः इत्यस्ति तर्हि एकस्मिन्नेव अधिकरणे वृक्षे प्रतियोगी अपि अस्ति कपिसंयोगः तस्य अभावः नाम कपिसंयोगाभावोऽपि अस्ति इत्यतः एतदुच्यते प्रतियोगी समानाधिकरणः किमिति प्रतियोगी समानाधिकरणः इत्युच्यते नाम प्रतियोगी अभावः इत्यनयोः समानम् अधिकरणम् अस्ति इत्यर्थः प्रतियोगी अनन्तरम् अभावयोः समानम् अधिकरणम् अस्ति इति भवति तदेव प्रतियोगी समानाधिकरणः इत्युच्यते स्पष्टम् अत्रैव इदानीं चिन्तयतु पुस्तके हस्तमस्ति तर्हि एकस्मिन्नेव अधिकरणे पुस्तके अत्र हस्तमस्ति अस्मिन् पार्श्वे नाम अधः अथवा पुरतः मम हस्तमस्ति अधः पुस्तकस्य अधः हस्तं नास्ति तर्हि एकस्मिन्नेव अधिकरणे पुस्तके प्रतियोगी अस्ति हस्तः अभावोऽपि अस्ति हस्ताभावः कुत्र नाम अधोदेशावच्छेदेन अधोदेशे किमस्ति हस्तस्य अभावः पुरतः देशे नाम नाम अत्र उपरि देशे हस्तस्य संयोगः अस्ति तर्हि एकस्मिन्नेव अधिकरणे पुस्तके हस्तसंयोगोऽपि अस्ति हस्तसंयोगस्य अभावोऽपि अस्ति तर्हि एतदुच्यते प्रतियोगी समानाधिकरणः प्रतियोगी अभावः उभयमपि एकस्मिन्नेव अधिकरणे भवति चेत् प्रतियोगी समानाधिकरणः इत्युच्यते स्पष्टं खलु अधुना अत्रापि पश्यतु लक्षणं किम् उक्तम् एतद् न लक्षणं किम् उक्तम् अत्र प्रतियोगी व्यधिकरणः भवेत् व्यधिकरणो नाम तर्हि किम् एकस्मिन्नेव अधिकरणे प्रतियोगी अभावः न भवेत् भिन्नभिन्न अधिकरणे भवेत् प्रतियोगी अस्ति इदानीं मम हस्तः अस्ति अत्र कुत्रचित् सङ्गणकस्य उपरि हस्तस्य अभावः वर्तते पुस्तके तर्हि प्रतियोगी अनन्तरं प्रतियोगी संयोगः वस्तुतः प्रतियोगी समानाधिकरणः एव भवति अस्तु भिन्नं किमपि उदाहरणम् अत्रैव पश्यामः तर्हि प्रतियोगी व्यधिकरणगुणाभावशून्यत्वं द्रव्यस्य लक्षणम् इति सिद्धान्तः प्रतियोगी व्यधिकरण गुणस्य अभावशून्यत्वं गुणाभावाभावः यथा अत्र उक्तं योग्यता नाम किम् उक्तं गुणाभावाभावः अत्रापि तदेव उक्तं गुणाभावशून्यत्वं नाम गुणाभावाभावः नाम गुणः एव
तर्हि प्रतियोगिव्यधिकरणः गुणः अस्ति चेत् तद्द्रव्यं भवति इत्यर्थः। तर्हि किं कः अर्थः पश्यामः। प्रतियोगिव्यधिकरणः गुणः अस्ति चेत् तर्हि द्रव्यम्। इदानीम् अत्र घटे प्रथमक्षणे रूपस्य अभावः, द्वितीयक्षणे रूपं, तर्हि एकस्मिन्नेव द्रव्ये घटे प्रथमक्षणे किमस्ति रूपाभावः, द्वितीयक्षणे किमस्ति रूपमस्ति। तर्हि एतत् किं जातं प्रतियोगी समानाधिकरणमेव जातं। प्रतियोगी कः रूपं प्रतियोगी, अभावः कस्य रूपाभावः। यथा अत्र कपिसंयोगः प्रतियोगी, कपिसंयोगाभावः एतद् अभावः प्रतियोग्यभावः नाम अभावः अनन्तरं प्रतियोगी, उभयमपि एकस्मिन्नेव अधिकरणे वृक्षे अस्ति। परन्तु अत्र प्रतियोगी कः रूपम् अस्ति कुत्र द्वितीयक्षणे घटे, नाम घटे अस्ति, रूपमस्ति कुत्र घटे, रूपाभावोऽपि अस्ति कुत्र घटे एव, परन्तु क्षणभेदेन भवतु, परन्तु रूपमस्ति घटे, रूपाभावोऽपि अस्ति घटे। तर्हि एतत् किं जातं प्रतियोगी समानाधिकरणमेव जातं, न तु प्रतियोगी व्यधिकरणं। तर्हि इदानीं प्रतियोगी व्यधिकरणगुणाभावशून्यत्वं, प्रतियोगी व्यधिकरणः गुणः किं रूपम् अस्ति वा, प्रतियोगी व्यधिकरणरूपम् अस्ति वा, अत्र किमस्ति प्रतियोगी समानाधिकरणरूपमेव अस्ति। तर्हि प्रतियोगी व्यधिकरणरूपं नास्ति, तत् शून्यत्वम् अस्ति। प्रतियोगी व्यधिकरणगुणः नास्ति इत्युक्ते प्रतियोगी व्यधिकरणगुणाभावशून्यत्वम् अस्ति, शून्यत्वम्। अस्य विवरणम् इतोपि श्वः वक्ष्यामि, किञ्चित् द्रष्टव्यं मया अपि अत्र। सामान्यतया अवगतं खलु प्रतियोगी समानाधिकरण्यमेव अस्ति, व्यधिकरणं नास्ति इति। इतोपि विवरणं श्वः पश्यामः। तर्हि एतावता पूर्वोक्तदोषाः वारिताः भवन्ति, तदपि अग्रे श्वः पश्यामः। तर्हि एतावत् भवतु।